नमस्ते। संस्कृतव्यवहारसाहस्री शिष्टाचारः। हरिः ओम्। सुप्रभातम्। नमस्ते। नमस्कारः। शुभरात्रिः। धन्यवादः। स्वागतम्। क्षम्यताम्। चिन्ता मास्तु। कृपया पुनः मिलामः। अस्तु। श्रीमन्, आर्ये, महोदये, साधु साधु, समीचीनम्। नमस्ते। नमस्ते। संस्कृतव्यवहारसाहस्री। परिचयः। भवतः नाम किम्? भवत्याः नाम किम्? मम नाम श्रीनाथः। एषः मम मित्रं गणेशः। भवान् किं करोति? अहम् अध्यापकः अस्मि। एषा मम सखी भवानी। भवती किं करोति? अहं विद्यार्थिनी अस्मि। अधिकारी अधिकारिणी, प्राध्यापकः प्राध्यापिका, न्यायवादी न्यायवादिनी, व्याख्याता व्याख्यात्री, अभियन्ता अभियन्त्री, लिपिकारः लिपिकारिणी, विक्रयिकः विक्रयिका। भवान् कुत्र कार्यं करोति? अहं यन्त्रागारे कार्यं करोमि। अहं कार्यालये कार्यं करोमि। अहं वित्तकोशे कार्यं करोमि। अहं माध्यमिकविद्यालये कार्यं करोमि। अहं महाविद्यालये कार्यं करोमि। अहं चिकित्सालये कार्यं करोमि। भवान् कस्यां कक्षायां पठति? अहं स्नातकप्रथमवर्षे पठामि। नमस्ते। नमस्ते। संस्कृतव्यवहारसाहस्री। भवान् किं पठति? अहं विज्ञानं पठामि। भवतः गृहं कुत्र अस्ति? मम गृहमपि जयनगरे अस्ति। जयनगरे कुत्र? न्यायालयभवनस्य पार्श्वे या वीथिः अस्ति तस्याम्। आगच्छतु कदापि मम गृहम्। आम्, अवश्यम् आगमिष्यामि। कथम् अस्ति भवान्? अहं कुशली अस्मि। कुशलं किम्? आम्, कुशलम्। गृहे सर्वे कुशलिनः किम्? आम्, सर्वे कुशलिनः। कः विशेषः? का वार्ता? कोऽपि विशेषः? भवान् एव वदतु। भवान् कुतः आगच्छति? अहं गृहतः आगच्छामि। अहं शालातः आगच्छामि। अहं तः आगच्छामि। भवान् कुत्र गच्छति? नमस्ते। नमस्ते। संस्कृतव्यवहारसाहस्री। अहं कार्यालयं गच्छामि। अहं गृहं गच्छामि। अहं पाठशालां गच्छामि। अहं विपणिं गच्छामि। भवतः विषये श्रुतवान् आसम्। मेलनेन बहु सन्तोषः। भवन्तं कुत्रापि दृष्टवान्। भवान् संस्कृतशिबिरम् आगतवान् किम्? तर्हि कुत्र दृष्टवान्? आम्, तर्हि तत्रैव दृष्टवान्। मित्रमेलनम्। हरिः ओम्। कथम् अस्ति भवान्? अहं सम्यक् अस्मि। एषु दिनेषु भवतः दर्शनमेव नास्ति। एषु दिनेषु बहु कार्यव्यस्तः अस्मि। कुत्र आसीत् भवती एतावन्ति दिनानि? ह्यः एव भवतीं स्मृतवान्। नमस्ते। नमस्ते। संस्कृतव्यवहारसाहस्री। अहं शिमलानगरं गतवती आसम्। वयं सर्वे मिलित्वा एव तत्र गच्छामः। परश्वः किम्? कस्मिन् समये? 3 वादने किम्?
3 मम अन्यत् कार्यम् अस्ति। तर्हि 4 गच्छामः। अस्तु, किमर्थं विलम्बः? प्रस्थानसमये मम यानस्य चक्रं भ्रष्टम् अभवत्। वयं बहुकालं प्रतीक्षितवन्तः। क्षम्यतां, मम कार्यमेव न समाप्तम्। तद्दिने भवान् किमर्थं न आगतवान्? तद्विषये पूर्णतया विस्मृतवान् एव। अन्ये सर्वे आगतवन्तः आसन् किम्? आम्, वृन्दां विहाय अन्ये सर्वे आगतवन्तः। मम अपि बहु इच्छा आसीत्, किन्तु न शक्तवान्। नमस्ते। नमस्ते, संस्कृतव्यवहारसाहस्री। ह्यः भवतीं बहुवारं दूरभाषां कृतवती। वयं सर्वे मम मातुलगृहं गतवन्तः। अद्य अत्र कथम् आगमनम्? अत्र वित्तकोशे किञ्चित् कार्यम् आसीत्। अत्र त्वरितकार्यम् आसीत्, अतः आगतवती। भवान् एव किं दूरतः न ज्ञातवान् एव? बहु कृशः अभवत् भवान्। मम विषमज्वरः जातः आसीत्। आगच्छतु, गृहं गच्छामः। इदानीं किम्? इदानीं किञ्चित् कष्टम्। किं मित्र एवं वदति? किञ्चित् कालं तिष्ठतु। इदानीं न शक्यते भोः। किमर्थम् एव त्वरा? इतोपि समयः अस्ति खलु? नास्ति मित्र, इतः तत्र प्राप्त्यर्थम् एव 1 घण्टा आवश्यकी। नमस्ते। संस्कृतव्यवहारसाहस्री। यथा भवान् इच्छति। अभिनन्दनं, भवत्या उद्योगः लब्धः इति श्रुतम्। आम्, धन्यवादः। कुत्र उद्योगं करोति भवती? कस्याञ्चित् विज्ञापनसंस्थायां कार्यं करोमि। मिष्टान्नं कदा ददाति? मङ्गलवासरे गृहमेव आगच्छतु। इदानीं मया त्वरणीयम्। तिष्ठतु सखी, काफी पिबामः। अस्तु, पिबामः। क्षम्यतां, स्थातुं मम समयः नास्ति। पुनः कदा मेलिष्यामः? श्वः सायं मेलिष्यामः किम्? आम्, तत्रैव आगमिष्यामि। भवतः नूतनं गृहं कुत्र अस्ति? एषः मम गृहसङ्केतः। ओहो, मम भगिन्याः गृहसमीपे अस्ति। नमस्ते। संस्कृतव्यवहारसाहस्री। मम पत्रं प्राप्तवान् किम्? आम्, इदानीमेव प्राप्तवान्। अत्र कति दिनानि तिष्ठति भवान्? इतोपि दिनद्वयम् अस्मि। तर्हि भवन्तं गृहे एव पश्यामि। भवतः समीपे सम्भाषणीयम् अस्ति। यदा कदापि आगच्छतु। मोहनस्य दुर्घटना अभवत् इति श्रुतवान्। आम्, सः स्टोकात् मुक्तः। तेन सह मिलितवान् किं भवान्? कस्मिन् चिकित्सालये अस्ति सः? सः लोहिया चिकित्सालये अस्ति। एतां वार्तां श्रुतवती किम्? चिन्तां मा करोतु, सर्वं सम्यक् भविष्यति। भवती अपि एतत् अङ्गीकरोति किम्? भवान् अपि कथं विश्वासं कृतवान्? तस्य कथनशौल्या एव अहं प्रभावितः। सुलभतया तस्य जाले पतितवान्। एवं भवति कदाचित्। नमस्ते। संस्कृतव्यवहारसाहस्री। अस्माकं मेलनानन्तरं बहुकालः अतीतः। समयः कथम् अतिशीघ्रम् अतीतः। युक्ते समये आगतवान्। किञ्चित् कालं भवतः यानं ददाति किम्? इदानीं मया अपि अन्यत्र गन्तव्यम् अस्ति। अहं शीघ्रं प्रत्यागमिष्यामि। कदा प्रत्यागमिष्यति? अर्धघण्टाभ्यन्तरे आगच्छामि।
याने तैलं नास्ति। एवं किम्? चिन्ता नास्ति, परिहासाय उक्तवान् मित्र। अन्यथा मा चिन्तयतु। एकनिमेषस्य विलम्बः चेत् अहम् अगमिष्यम्। एषः एकः आगत्य सर्वदा पीडयति। सः गतवान् किम्? भवन्तं द्रष्टुं सः पुनः आगच्छति खलु? सः विश्वासयोग्यः किम्? नमस्ते। संस्कृतव्यवहारसाहस्री। वक्तुं न शक्यते। भवान् आगच्छति किम् अस्माभिः सह? आगच्छतु, किञ्चित् अटित्वा आगच्छामः। शीतपेयं पाययति किं भवान्? शीतपेयं मास्तु, पयोहिमं खादामः। शीघ्रं गच्छामः भोः, नो चेत् माता तर्जयति। कथं गच्छति भवती तत्र? अहं पादाभ्यां गच्छामि। अहमपि किञ्चित् दूरं भवत्या सह आगच्छामि। प्रयाणम्। इतः विकासपुरीं गन्तुं लोकयानं लभ्यते किम्? आम्, लभ्यते। जनकपुरी लोकयानस्य का संख्या? 77,265 च लोकयानद्वयमपि जनकपुरीं गच्छति। तस्मिन् लोकयाने महान् सम्मर्दः अस्ति। तस्मिन् लोकयाने संख्याफलकं वा नामफलकं वा किमपि नास्ति। नमस्ते। संस्कृतं व्यवहारसाहस्री। इदानीम् एव एकं तीव्रगतिलोकयानं गतम्। शीघ्रम् आगच्छतु, लोकयानं प्रस्थितम्। वातायनसमीपे रिक्तं स्थलम् अस्ति। कदा वा निर्गच्छति एतत् लोकयानम्? निर्गमनसमयः 10:06 अस्ति। अग्रे गच्छतु, परिवर्तं ददातु। अग्रिमस्थानके अवतरणीयं किम्? अहं यात्रापत्रं क्रीणामि। गिरिनगरार्थं यात्रापत्रद्वयं ददातु। शीघ्रम् अवतरतु। बहु दूरे अस्ति किम्? इतः केवलं 10 निमेषाणां मार्गः। रेलयानम्। यात्रापत्रं कुत्र क्रेतव्यम्? यात्रापत्रस्य क्रयणस्थानं तत्र अस्ति, पश्यतु। तत्र बहु दीर्घः अनुपङ्क्तिः अस्ति। आरक्षणस्य प्रार्थनापत्रं कुत्र लभ्यते? नमस्ते। संस्कृतव्यवहारसाहस्री। पृच्छाविभागे पृच्छामः। 10दिनाङ्कस्य कृते आरक्षणं न लब्धम् एव भोः। 5 स्थानकप्रवेशकानि ददातु। आरक्षणं निश्चितम् अभवत् किम्? न, इतोपि प्रतीक्षासूच्याम् अस्ति। भवत्याः यानकक्षस्य कः क्रमाङ्कः? भवतः आसनक्रमाङ्कः कः? मम आसनक्रमाङ्कः 29 अस्ति। GT यानस्य घण्टात्रयस्य विलम्बः। भवतां कति यानपेटिकाः सन्ति? बहु अधिकवस्तूनि सन्ति। भारवाहकः आवश्यकः एव। धनविषये जागरूकः भवतु। सर्वं स्वीकृतवान् किल? भवान् शीघ्रं न गच्छति चेत् यानं न लभ्यते। यात्रापत्रस्य किं मूल्यम्? यात्रापत्रनिरीक्षकं निवेदयामः। नमस्ते। संस्कृतव्यवहारसाहस्री। यानम् अत्र कियत् कालं तिष्ठति? निमेषत्रयं केवलम्। यानं देहलीं कस्मिन् समये प्राप्नोति? 10 वादने प्राप्नोति। इतोपि घण्टाद्वयम् अस्ति।
किञ्चित् समञ्जनं कुर्मः। कृपया सर्वबन्धकं स्वीकरोतु। एतत् व्यजनं न चलति। वातायनम् उद्घाटयति किम्? अवश्यम्। प्रवासतः प्रतिनिवर्तनम्। कदा आगतवती? अद्य प्रातः आगतवती। केन यानेन आगतवती? अहं हिमाचल एक्स्प्रेस् यानेन आगतवती। कथम् आसीत् प्रवासः? उत्तमम् आसीत्। कति दिनानां प्रवासः आसीत्? 10 दिनानां। तत्र अहं दिनत्रयं स्थितवती। नमस्ते, संस्कृतव्यवहारसाहस्री। एकाकिनी गतवती किम्? न, अहं मम परिवारेण सह गतवती। बहु श्रान्तः अस्मि भोः। मार्गे दुर्घटना अभवत्। विशेषतया कोऽपि न व्रणितः। लोकयानेन गच्छामः। कः तदर्थं प्रतीक्षते भोः? त्रिचक्रिकया एव गच्छामः। कदा प्रस्थितवान्? परह्यः रात्रौ प्रस्थितवान्। किं सर्वं दृष्टवान्? गङ्गोत्री बहु सुन्दरी अस्ति भोः। सः जलप्रपातः नाम महत् अद्भुतम्। तत् अहं द्रष्टुं न शक्तवती। दीपावलीकारणतः याने महान् सम्मर्दः आसीत्। अविस्मरणीयः प्रवासः आसीत्। छात्राः: कस्मिन् महाविद्यालये पठति भवती? नमस्ते, संस्कृतव्यवहारसाहस्री। अहं विश्वेश्वरय्या अभियान्त्रिकमहाविद्यालये पठामि। अस्माकं भौतिकशास्त्रस्य अध्यापकः उत्तमः अस्ति। प्रथमकालांशं न आगतवान्? अद्य उत्थाने विलम्बः अभवत्। लोकयानं न प्राप्तम्। अर्थशास्त्रस्य व्याख्याता न आगतवान्। अद्य महाविद्यालये परिचर्चा स्पर्धा अस्ति। भवती भागं गृह्णाति किम्? न, मम सखी भागं गृह्णाति। एतत् पुस्तकम् अद्य प्रत्यर्पणीयं भोः, नो चेत् दण्डः दातव्यः भवेत्। अद्य चलच्चित्रं द्रष्टुं गच्छामः किम्? श्वः जीवशास्त्रस्य प्रात्यक्षिकपरीक्षा अस्ति सखे। भवत्याः टिप्पणीं ददाति किम्? ह्यः एव गिरीशः स्वीकृतवान्। अद्य गृहे एव त्यक्त्वा आगतवती। तद्दिने अहं वर्गं न आगतवान् आसम्। नमस्ते, संस्कृतव्यवहारसाहस्री। एकनिमिषार्थं लेखनीं ददातु मित्र। प्रतिदातुं मा विस्मरतु। आगच्छतु भोः, क्रीडामः। जोशीमहोदयस्य कक्ष्या अस्ति किम् अद्य? पदवी 93तमे वर्षे समापिता किम्? सम्यक् न स्मरामि भोः। एतां दीर्घकथां पठितवान् किम्? बहु पूर्वमेव पठितवान्। अद्य कक्ष्याः न भविष्यन्ति। प्राचार्यः बहु कठोरः अस्ति भोः। परीक्षा लेखनीया चेत् 70% उपस्थितिः अनिवार्या एव। वार्षिकोत्सवे वयम् एकं संस्कृतनाटकं कुर्मः। श्वः छात्रासङ्घस्य निर्वाचनं भविष्यति। एतस्मिन् वर्षे पाठनशुल्कं वर्धितम् अस्ति।
परीक्षारम्भः कदा इति ज्ञातं किम्? आम्, वेलापत्रिका ह्यः एव आगता। नमस्ते, संस्कृतव्यवहारसाहस्री। प्रश्नपत्रयोः मध्ये अवकाशः अस्ति किम्? केवलं दिनद्वयस्य अस्ति। परीक्षा अग्रे नीता। सज्जता कथम् अस्ति? पठितं किमपि न स्मरामि भोः। तृतीयपत्रस्य पाठ्यांशः एव न समाप्तः। प्रवेशपत्रं परश्वः लप्स्यते। परीक्षासमयः कः? प्रातः 8:00 तः 10:00। किं परीक्षाकेन्द्रं प्राप्तवती भवती? केन्द्रं मम गृहस्य समीपे अस्ति। प्रश्नपत्रं कथम् आसीत्? अतीव सुलभम् आसीत्। बहु क्लिष्टम् आसीत्। सामान्यम् आसीत्। समयः अपर्याप्तः अभवत्। प्रश्नेषु विकल्पः एव न आसीत्। नमस्ते, संस्कृतव्यवहारसाहस्री। अहं प्रश्नद्वयस्य उत्तरं लेखितुं न शक्तवती। प्रात्यक्षिकपरीक्षा समाप्ता। प्रात्यक्षिकपरीक्षायाः परीक्षकः उत्तमः आसीत्। मौखिकपरीक्षा कथम् अभवत्? सम्यक् न आसीत्। फलितांशः कदा प्रकटितः भविष्यति? इतोपि एकमासः अस्ति। अग्रिमसप्ताहे प्रकटितः भविष्यति। प्रतिशतं कति अङ्काः प्राप्ताः? मम 80% अङ्काः आगताः। सः एकस्मिन् विषये अनुत्तीर्णः। अङ्कद्वयेन मम प्रथमस्थानं गतम्। तस्य फलितांशः निरुद्धः अस्ति। सा एतस्य पत्रस्य पुनर्मूल्याङ्कनार्थम् आवेदनं करिष्यति। इतः परं मासद्वयस्य विरामः। अग्रिमवर्षे अहं सम्यक् अध्ययनं करिष्यामि। नमस्ते, संस्कृतव्यवहारसाहस्री। चलच्चित्रम्। तत् नूतनं चलच्चित्रं दृष्टवती किम्? परह्यः एव वयं दृष्टवन्तः। चित्रगृहं पूर्णम् आसीत्। वयं प्रवेशकानि अपि न प्राप्तवन्तः। छायाचित्रणं बहु सुन्दरम् अस्ति। कथा सामान्या एव। नायकस्य अभिनयः अद्भुतः अस्ति। सङ्गीतं श्रुतिमधुरम् अस्ति। अहम् एतत् 4th वारं पश्यन् अस्मि। सः बहु प्रसिद्धः दिग्दर्शकः। नूतनं किमपि न आसीत्। बहु जामितकारकम् आसीत्। एतस्य चलच्चित्रस्य कृते सा सर्वोत्तम अभिनेत्री इति पुरस्कारं प्राप्तवती। मह्यं विनोदपूर्णम् अथवा रहस्यमयं चलच्चित्रं रोचते। एषः मम प्रियतमः अभिनेता। एतस्याः सर्वाणि चलच्चित्राणि काल्पनिकविज्ञानकथाः भवन्ति। युद्धकलाविषयकं बहु आकर्षकं चलच्चित्रम् अग्रिममासे आगमिष्यति। नमस्ते, संस्कृतव्यवहारसाहस्री। अहम् अवश्यं तद् द्रक्ष्यामि। शिक्षकाः। प्राचार्यः आगतः किम्? अस्मिन् वर्षे परीक्षायाः आरम्भः मार्चमासे भविष्यति। गणितस्य अध्यापकः अस्ति किम् इति पश्यतु। परश्वः विरामः भविष्यति। भवतः विभागे कति छात्राः सन्ति? मम विभागे 30 छात्राः सन्ति।
भवतः वेतनश्रेणी का? वार्तापत्रं पठितवान् किम्? सर्वकारेण अस्माकम् अभियाचनाः अङ्गीकृताः। 30% अधिवेतनम् उद्देशितम् अस्ति। एतस्य नियमस्य अन्वयः अग्रिमवर्षतः भविष्यति। परीक्षाविभागस्य उत्तरदायित्वं मम अस्ति। क्रीडाविभागस्य प्रमुखः कः अस्ति? विज्ञानकार्यशाला आयोजनीया अस्ति। नमस्ते। संस्कृतव्यवहारसाहस्री। आन्तर्शालेयन नृत्यस्पर्धायाम् अस्माकं छात्राः प्रथमपुरस्कारं प्राप्तवन्तः। अग्रिमे रविवासरे पालकशिक्षकमेलनं भविष्यति। एतस्य मातरम् आह्वयिष्यामि। अहं विरामस्य निवेदनपत्रं दत्तवान् अस्मि। सः अद्य अर्धदिनस्य विरामं स्वीकृतवान्। लिपिकारः अद्य न आगतवान् एव। इदानीं भवतः कालांशः अस्ति किम्? न, इदानीम् अहं कार्यरहितः अस्मि। संशयः अस्ति चेत् पृच्छतु। ज्ञातं किम्? टिप्पणीं लेखितवन्तः किम्? अद्य एतावदेव पर्याप्तम्। एतस्य अनुच्छेदस्य अन्ते समापयामः। कृपया पुनः एकवारं वदतु। श्वः कक्ष्या आगमनतः पूर्वम् एतत् पठित्वा आगच्छतु। एतत् अहं न ज्ञातवान्। किं भोः, सम्यक् पठति खलु? नमस्ते। संस्कृतव्यवहारसाहस्री। भवान् भवतः विशेषकार्यम् इतोपि न दत्तवान्। प्रश्नपत्रिका सज्जीकृता किम्? आम्, आरम्भं कृतवान् अस्मि। एषः एकम् अपि प्रश्नं सम्यक् न उत्तीर्णवान्। कोऽपि उत्तरं जानाति किम्? किं भोः कोलाहलः? इदानीन्तनछात्रास्तु। एतस्य वर्षस्य फलितांशः कथम् अस्ति? गतवर्षस्य अपेक्षया उत्तमम्। सः कथम् एतावतः अङ्कान् प्राप्तवान्? परीक्षकाणाम् औदार्यम्। ग्रीष्मविरामस्य आरम्भः कदा? साक्षात्कारार्थं 35 जनाः आगतवन्तः। स्त्रियः। गृहकार्यं समाप्तं किम्? आम्, समाप्तप्रायम्। गतानि 2-3 दिनानि कुत्र आसीत् भवती? नमस्ते। संस्कृतव्यवहारसाहस्री। अहं मातृगृहं गतवती। एषु दिनेषु श्यामलयां मिलितवती किम्? मम प्रातः आरभ्य बहुकार्याणि। कर्मकरी अद्य पुनः न आगतवती। अतिथयः श्वः आगमिष्यन्ति। अद्य शाकविपणिं गच्छामः किम्? अद्य समयः नास्ति भोः, श्वः गमिष्यामः। अग्रिममासे वयं वस्त्रप्रक्षालनयन्त्रं क्रेषयामः। समीपे एकः नूतनः सर्ववस्तु आपणः उद्घाटितः अस्ति। रमायाः पुत्र्याः विवाहः निश्चितः इति श्रुतवती। अद्य आरभ्य तस्मिन् आपणे काचपात्राणां न्यूनमूल्येन विक्रयणम् अस्ति। किञ्चित् शर्करां ददाति किम्? एतस्य पाककृतिं मां वदति किम्? आगच्छतु, देवालयं गच्छामः। नमस्ते।
संस्कृतव्यवहारसाहस्री। वेशभूषणानि। एतत् युतकं सुन्दरम् अस्ति। एतत् पादत्राणं नूतनं किं मित्र? एतां शाटिकां कुत्र क्रीतवती? अञ्चलः कथम् अस्ति? एतस्याः शाटिकायाः अनुरूपः चोलः एव न लब्धः। भवतः ऊरुकस्य विन्यासः विशिष्टः एव भोः। अत्याधुनिकः विन्यासः मित्र। मम समीपे अपि एतादृशं कर्णाभरणम् अस्ति। शाटिकायाः परिणाहः बहु न्यूनः। एषः वर्णः भवत्याः युज्यते। एतस्य स्वेदकस्य कृते कियत् दत्तवान्? अहं नूतनम् ऊरुकं क्रेतुम् इच्छामि। तस्य केशविन्यासं पश्यतु। बहु सुन्दरमस्ति खलु एतत्? शाटिकया सा प्रौढा इव दृश्यते। कङ्कणस्य विन्यासः आकर्षकः अस्ति। तादृशी शाटिका आवश्यकी। नमस्ते। संस्कृतव्यवहारसाहस्री। कार्यालयः। अत्र हस्ताङ्कनं करोतु। आगामिसप्ताहे मां पश्यतु। कार्यालये भवान् कस्मिन् स्थाने नियुक्तः? अहं विक्रयणविभागस्य व्यवस्थापकः अस्मि। भवान् कति दिनानां विरामं स्वीकरोति? प्रतिदिनं भवान् विलम्बेन आगच्छति। कार्यालयस्य समयः समाप्तः। श्वः आगच्छतु। आयकरविभागतः पत्रम् आनीतं किम्? एतस्य प्रतिलिपिं सर्वेभ्यः प्रेषयतु। तत् पत्रं कदा ददाति? 5 निमेषेषु कृत्वा ददामि। सः विरामं स्वीकृतवान् अस्ति। तं देयादेशं वित्तकोषे निवेशितवान् किम्? एतद्विषये श्वः मां पुनरपि स्मारयतु। एतेन आवेदनपत्रेण सह छायाचित्रमपि आवश्यकम्। नमस्ते। संस्कृतव्यवहारसाहस्री। भवतः कृते सन्देशद्वयम् अस्ति। कृपया उपविशतु। तस्य स्थानपरिवर्तनम् अभवत्। तस्याः पदोन्नतिः अभवत्। मन्त्रिणा सह मेलनसमयः निश्चितः अभवत् किम्? श्वः सर्वेषां कार्यालयसदस्यानाम् एकं मेलनं भविष्यति। मेलनस्य समयः कः? सिन्हामहोदयः भवन्तम् आहूतवान्। सः कदा आगमिष्यति? अस्तु, परिशीलयामः। सा सञ्चिका कस्य समीपे अस्ति? आगच्छतु, चायं पिबामः। भोजनविरामः कदा? अस्माकम् अधिकारी शीघ्रकोपी अस्ति। सः बहु समयपालकः। लेखापरीक्षणं कदा अस्ति? श्वः सर्वेषां कर्मचारिणां कार्यावरोधः भविष्यति। तद्विषये अहं विस्मृतवान् एव। एतत् कस्य उत्तरदायित्वम्? भवतः कार्येन अहं सन्तुष्टः अस्मि। नमस्ते। संस्कृतव्यवहारसाहस्री। आरोग्यम्। कथम् अस्ति भवतः स्वास्थ्यम्?
कथम् अस्ति भवत्याः स्वास्थ्यम्? इदानीं सम्यक् अस्ति। मम महती पादवेदना अस्ति। वैद्यः रक्तपरीक्षां कारयितुम् उक्तवान्। श्वः उदरस्य क्षकिरणपरीक्षा करणीया भविष्यति। रक्तपरीक्षायाः परिणामपत्रं कदा प्राप्यते? अस्थिभङ्गः कथम् अभवत्? सोपानतः पादः स्खलितः, अतः पतितवान्। औषधबन्धं कदा निष्कासयन्ति? ह्यः बहुवारं वमनम् अभवत्। मम वमनशङ्का अस्ति। वैद्यं दृष्टवान् किम्? किमर्थं तावत् क्षुवति? मम धूली प्रत्युर्जता अस्ति। अहम् अतीव श्रान्तिम् अनुभवामि। मुखस्य किम् अभवत्? नमस्ते। संस्कृतव्यवहारसाहस्री। पलाण्डुप्रत्यूर्जता कारणतः विस्फोटम् अभवत्। मम शिरः भ्रमति। ज्वरः अस्ति किम्? बहु कृशा अभवत् भवती। मम स्वास्थ्यं सम्यक् न आसीत्। प्रतिदिनं सूच्यौषधद्वयं स्वीकरणीयम् अस्ति। लवणं न्यूनं खादितुम् उक्तवती वैद्या। सः चिकित्सालयं प्रवेशितः। तस्याः कृते कूपीत्रयं रक्तम् आवश्यकम्। समये रोगस्य निदानम् अभवत्, अतः सा रक्षिता। मम मधुमेहः अस्ति इति वैद्यः उक्तवान्। अहं होमियोपथी औषधानि एव स्वीकरोमि। एकसप्ताहस्य औषधं दत्तवान् वैद्यः। मम यकृते कोऽपि समस्या अस्ति। तस्याः हृदयाघातः अभवत्। मम प्रातः आरभ्य स्वल्पा शिरोवेदना। नमस्ते। संस्कृतव्यवहारसाहस्री। दूरभाषा। हरिः ओम्। एतत् महेशमहोदयस्य गृहं किम्? एषा 351789। संस्कृतभारत्याः कार्यालयः किम्? कः सम्भाषणं करोति? अहम् अरुणः वदामि। केन सह वक्तुम् इच्छति? लतया सह वक्तुम् इच्छामि। कृष्णः गृहे अस्ति किम्? क्षम्यतां, सः गृहे नास्ति। कृपया एतं सन्देशं तं सूचयति किम्? आम्, एकं क्षणं तिष्ठतु। तां दूरभाषां कर्तुं सूचयामि। भवतः दूरभाषासङ्ख्या का? क्षम्यताम्, असम्यक् सङ्ख्या। तस्य दूरभाषा व्यस्ता अस्ति। अस्माकं दूरभाषा निष्क्रिया अस्ति। किञ्चित् उच्चैः वदतु। स्थापयामि किम्? नमस्ते। संस्कृतव्यवहारसाहस्री। ह्यः बहुवारं दूरभाषां कृतवान्। कोऽपि न उन्नीतवान्। वयं बहिः गतवन्तः। कृपया मोहनम् आह्वयति किम्? अस्तु, श्वः पुनः दूरभाषां करिष्यामि। तस्याः समीपे मम दूरभाषासङ्ख्या नास्ति। दूरभाषासङ्ख्या निर्देशिका कुत्र अस्ति? दूरभाषाकेन्द्रस्य सङ्ख्या का? वाणिज्यम्। पलाण्डुमूल्यं किम्? 6 रूप्यकाणि प्रतिपादम्। नारङ्गफलानि सन्ति किम्?
आम् सन्ति। 12 किं मूल्यम्? 12 20 रूप्यकाणि। मह्यं 12 ददातु। 1 किलो मुद्गदालं ददातु। तण्डुलाः सम्यक् न सन्ति। एतत् बहु महार्हम् अस्ति। नमस्ते। संस्कृतव्यवहारसाहस्री। नीलदन्तफेनः अस्ति किम्? एतत् फेनकं मास्तु। शर्करां कियत् ददामि? 2 किलो ददातु। एतत् वस्त्रं कुत्र क्रीतवती? तस्मिन् आपणे वस्त्रवैविध्यं भवति। भवान् बहु मूल्यं वदति। एतत् पुस्तकम् अस्ति किम्? क्षम्यतां, सद्यः नास्ति। कदा लभ्यते? प्रायः दिनद्वयानन्तरम्। एतावता न्यूनमूल्येन अन्यत्र कुत्रापि न लभ्यते। 50 रूप्यकाणि स्वीकरोतु। न, तत्र विवादः नास्ति। मूल्यं निश्चितम्। कृपया प्राप्तिपत्रं ददातु। भवत्याः किम् आवश्यकम्? निमेषद्वयं तिष्ठतु, ददामि। पार्श्वापणे पृच्छतु। मम गणनां समापयतु भोः शीघ्रम्। नमस्ते। संस्कृतव्यवहारसाहस्री। उत्तमं नास्ति चेत् प्रत्यर्पयिष्यामि। गणनायां दोषं कृतवान्। 1 रूप्यकं न्यूनम् अस्ति। वातावरणं। वायुः एव न वाति। किम् एषा उष्णता? किं भोः, भवान् स्वेदेन क्लिन्नः अस्ति। घर्मो घर्मः। आरात्रि वृष्टिः आसीत्। प्रातः आरभ्य एवमेव वृष्टिः। महती वृष्टिः। यद्वा तद्वा वृष्टिः। अत्र वायुः सुष्ठु वाति। शैत्यमहो शैत्यम्। अद्य किञ्चित् शैत्यम् अधिकम्। ह्यः तत्र हिमपातः अभवत् इति श्रुतवान्। भवतः वृष्टिप्रावारकं मा विस्मरतु। समुद्रतटप्रदेशे झञ्झावातः अस्ति। भोजनम्। अद्य कः अल्पाहारः? अद्य कः प्रातराशः? नमस्ते। संस्कृतव्यवहारसाहस्री। पुनः सुपिष्टकं मास्तु भोः। अद्य अल्पाहारार्थम् उपमा अस्ति। अम्ब बुभुक्षा भवति। आगच्छतु, परिवेषणं करोमि। पाकः सिद्धः किम्? मम तु अतीव बुभुक्षा। व्याघरणं कृतं चेत् पाकः सिद्धः एव। पाकः तदा एव सिद्धः। स्थालिकाः स्थापिताः किम्? सर्वे मिलित्वा एव भोजनं कुर्मः। 1 चषकम् आनयतु। हस्तौ प्रक्षालितवान् किम्? परिवेषणं कृतं, शीघ्रम् आगच्छतु। कियान् विलम्बः भोः, शीघ्रम् आगच्छतु। पाकः शीतलः भवति। आगच्छतु, भोजनं कुर्मः। इदमिदानीं भोजनं समाप्तम्। आगच्छतु, अस्माभिः सह भोजनं करोतु। मम भोजनम् अभवत्। अस्तु, तर्हि केवलं पायसं वा स्वीकरोतु। नमस्ते। संस्कृतव्यवहारसाहस्री। पायसं मह्यं बहु अरोचत।
अम्ब मह्यम् इतोपि आवश्यकम्। मम पिपासा अस्ति। चषके जलं पूरयतु। अन्नं बहु उष्णम् अस्ति। छोले व्यञ्जनं रुचिकरम् अस्ति। व्यञ्जने लवणं न्यूनम् अस्ति। अद्य किमपि रुचिकरं नास्ति। रोटिका आवश्यकी किम्? आम्, परिवेषयतु। मह्यम् अन्नम् इतोपि परिवेषयतु। तत् मरीचिकायाः उपसेचनं पुनः परिवेषयतु। आम्रस्य अवलेहः बहु कटु अस्ति। सूपः अस्ति किम्? अहं सारं न इच्छामि। मधुररोटिकां पुनः स्वीकरोतु। स्वल्पं परिवेषयतु, तावत् न आवश्यकम्। बहु परिवेशितवती। अधिकं नास्ति भोः। किं भोः, सङ्कोचम् अनुभवति किम्? नमस्ते। संस्कृतव्यवहारसाहस्री। निःसङ्कोचं भोजनं करोतु। सङ्कोचः मास्तु। यत् आवश्यकं तत् पृच्छतु। न रोचते किम्? किं भोः, भवान् तु किमपि न खादति। अहं मधुरं न खादामि। दध्यन्नं परिवेषयामि किम्? तक्रम् इच्छति किम्? आम्ररसः बहु मधुरः। घृतं न परिवेशितवती। भवता वक्तव्यम् आसीत् खलु? एतस्य रुचिं पश्यतु। किञ्चित् शर्करां योजयतु, सम्यक् भवेत्। एतत् तिक्तम् अस्ति। अम्ब, मम एतत् मास्तु। भोजनं सम्यक् करोति चेत् मधुरं ददामि। स्थालिकायां यत् अस्ति तत् सर्वं समापनीयम्। एतत् मह्यं न रोचते। सम्यक् चर्वणं करोतु। किञ्चित् स्वीकरोतु। नमस्ते। संस्कृतव्यवहारसाहस्री। मास्तु, एतावत् पर्याप्तम्। अद्य मम मध्याह्नभोजनं विलम्बेन अभवत्। अद्य पाकः रुचिकरः अस्ति। अद्य भूरिभोजनम् आसीत्। कः जलम् आवश्यकम् इति उक्तवान्? भोजनम् अरोचत किम्? आम्, बहु अरोचत। समयः। कः समयः? 1:00। तस्याः रेलयानं कदा आगमिष्यति? 3:00 आगमिष्यति। अहं 2:00 भवतः गृहम् आगच्छामि। 2:15 गृहतः प्रस्थानं कुर्मः। 5:30 वयं तत्र प्राप्स्यामः। 1:30 सः गृहे भविष्यति। कार्यक्रमस्य आरम्भः कदा? 6:15 इति उक्तवान्। 2.5 घण्टात्मकः कार्यक्रमः। नमस्ते। संस्कृतव्यवहारसाहस्री। 3:00। सपादचतुर्वादनं। 4:30। पादोनपञ्चवादनं। 5:03। 5:03। 10:03। 40:03। नमस्ते। संस्कृतव्यवहारसाहस्री। संस्कृतवार्ताः सायं 10:06। शाला 10:00तः खलु? इतोपि यथेष्टं समयः अस्ति। यथार्थः समयः कः? सः 6:00तः 7:00पर्यन्तं योगासनं करोति।
द्वाविंशत्यधिकषड्वादनस्य स्थानीयरेल्यानं गतं किम्? 35:अधिकचतुर्वादने मतगणना आरम्भः। रविवासरे कः दिनाङ्कः? रविवासरे 24तमदिनाङ्कः। 15 दिनाङ्के कः वासरः? भवतः शाला कदा आरब्धा? भवतः जन्मदिनाङ्कः कः? रात्रौ 1:15 सा वार्ता आगता। समये आगच्छतु। पितरः पुत्राः च। अम्ब अहं क्रीडितुं गच्छामि। शीघ्रं प्रत्यागच्छतु। नमस्ते। संस्कृतव्यवहारसाहस्री। बहुविलम्बेन मा आगच्छतु। पितः अत्र भवतः हस्ताङ्कनम् आवश्यकम्। तत् अत्र आनयतु। भवता बहु एव न्यूनाः अङ्काः प्राप्ताः एतस्यां परीक्षायाम्। शिक्षकः सम्यक् न पाठयति एव। भवान् मां पूर्वं किमर्थं न उक्तवान्? किम् अभवत्? किमर्थं रोदनम्? एषः सोपानतः पतितवान्। अम्ब अत्र वेदना भवति। आगच्छतु, औषधं लेपयामि। गत्वा शयनं करोतु। एतानि वस्त्राणि परिवर्तयतु। अम्ब मम समवस्त्रं कुत्र अस्ति? कपाटिकायां पश्यतु। पितः मम कृते एतादृशं क्रीडनकम् आवश्यकम्। अस्तु, पश्यामः। अम्ब वेणीबन्धं करोतु, शालायाः विलम्बः भवति। स्नानं कृतवान् किम्? हस्तौ सम्यक् प्रक्षालयतु। नमस्ते। संस्कृतव्यवहारसाहस्री। प्रथमं शिरोमार्जनं करोतु। आर्द्रवस्त्रं मा धरतु। युतकस्य कुड्मान् योजयतु। गृहपाठः समाप्तः किम्? तर्हि प्रथमं गृहपाठं समापयतु। भोजनसमये आह्वयामि, गच्छतु इदानीम्। अम्ब अद्य विद्यालये किम् अभवत् जानाति किम्? वदतु भवती। शालास्यूतं स्वस्थाने स्थापयतु। भवान् उत्तमः बालः। भवान् एतावत् पर्यन्तं कुत्र आसीत्? अत्रैव आसम्। मित्रेण सह गतवान् आसम्। अध्ययनं किमपि नास्ति किम्? परीक्षारम्भः कदा? पितः मम एकं नूतनं युतकम् आवश्यकम्। गतसप्ताहे एकं क्रीतवान् खलु? निखिल आपणतः कतिचन वस्तूनि आनयति किम्? नमस्ते। संस्कृतव्यवहारसाहस्री। वस्तूनि स्वस्थाने स्थापनीयानि इति कतिवारम् उक्तवती? अद्य महाविद्यालयं न गच्छति किम्? न, अद्य सर्वे मिलित्वा विजयस्य गृहं गच्छामः। किं निमित्तम्? परीक्षायां तस्य प्रथमक्रमाङ्कः आगतः, अतः सः भोजनम् अस्ति। अम्ब मम सख्याः दूरभाषा आगता आसीत् किम्? न, अद्य कस्यापि दूरभाषा न आसीत्। रजकः वस्त्राणि नीतवान् किम्? वस्त्राणि शुष्कयितुं प्रसारयतु।
अद्यतन दिनपत्रिका कुत्र अस्ति? पितरम् एकवारम् आह्वयतु। एतत् शाकं कर्तयति किम्? कृपया एतत् क्षिपतु। एकम् आसन्दम् आनयति किम्? एतत् किञ्चित् कालं गृह्णातु। दीपं ज्वालयतु। दीपं निर्वापयतु। कोलाहलं मा करोतु। द्वारे कः अस्ति इति पश्यति किम्? नमस्ते। संस्कृतव्यवहारसाहस्री। सन्ध्या आगतवती, द्वारम् उद्घाटयतु। अहं महाविद्यालयं गच्छामि। यानं वेगेन मा चालयतु। पितः श्वः तत्र गमिष्यामः किम्? तद्विषये मातरं पृच्छतु। भवान् किं कुर्वन् अस्ति? भवती अत्रैव उपविशतु। मम प्रत्यागमनपर्यन्तम् अत्रैव प्रतीक्षां करोतु। भवान् जलदेयकं पूरयितुं गच्छति किम्? मह्यं धनं ददातु। एतावत् न पर्यन्तम्। पितः अद्य परीक्षाशुल्कं दातव्यम् अस्ति। द्वारं पिदधातु। अवहितमनसा करणीयम्। श्रद्धया करणीयम्। इतः परम् एवं न कर्तव्यम्। भवान् वृथा कालहरणं करोति। पतिपत्न्यौ अद्य किञ्चित् पूर्वं गृहम् आगच्छति किम्? नमस्ते। संस्कृतव्यवहारसाहस्री। किमर्थं? कः विशेषः? सुमेधायाः गृहं गन्तव्यमस्ति। सायम् आगमनसमये शाकानि आनयति किम्? अद्य न शक्यते। पाकवस्तूनां सूचीम् आपणिकाय ददातु। रविवासरे तान् आह्वयामः किम्? कुञ्चिकां पार्श्वगृहे दत्त्वा गच्छामि। भवती 6 वादने तत्र प्राप्नोति तर्हि? अद्य अहं विलम्बेन गृहम् आगमिष्यामि। विनयः इतोपि गृहं न आगतवान् किम्? अद्य कार्यालये बहु वस्तुता आसीत्। वित्तकोशगमनं नाभवत् एव अद्यापि। प्रवीणः श्वः आगमिष्यामि इति उक्तवान्। विद्युद्देयकम् आगतम् अस्ति। तण्डुलाः समाप्तप्रायाः सन्ति। अद्य वेतनं लब्धम्। परीक्षायां पुष्करस्य उत्तमगुणाः नागताः। नमस्ते। संस्कृतव्यवहारसाहस्री। एकवारं वयं शिक्षकेन सह मिलामः। अग्रिमसप्ताहे गमिष्यामः। एकचषकं चायं करोति किम्? मिश्रकं सम्यक् कारितवान् अस्मि। एतानि वस्तूनि तत्र स्थापयति किं भवान्? एतत् युतकं समीकरोति किं भवान्? अद्य मार्गे यातायात अवरोधः आसीत्। श्वः बसयानचालकानां कार्यावरोधः भविष्यति। परश्वः सर्वकारीयविरामः भविष्यति। ग्रीष्मविरामे कुत्रापि गमिष्यामः। अजयस्य कृते कतिचन वस्तूनि क्रेतव्यानि सन्ति। पितामही दूरभाषां कृतवती। पितामहस्य पत्रम् आगतम् अस्ति। भवत्याः कृते दूरभाषा अस्ति। इदानीम् अपि स्नानं न कृतवान् किम्? तथा किमर्थं वदति? नमस्ते। संस्कृतव्यवहारसाहस्री। अवश्यं स्मित्वा आनयतु। तस्याः किम् आवश्यकम् इति पश्यति किं भवान्?
तस्मै औषधम् आनेतव्यम् अस्ति। श्वस्तननाट्यप्रयोगस्य प्रवेशकानि आनीतवान् अस्मि। किं साहाय्यम् आवश्यकम् इति वदतु। एतां स्थालिकां क्षालयति किम्? एतत् अद्य क्रीतवान्। तत्र सर्वे आगतवन्तः आसन्। भवान् अजयं पाठशालातः आनयति किम्? अहं भवत्या सह एव आगमिष्यामि। दुग्धार्थं धनं दातव्यमस्ति। रजकाय वस्त्राणि दत्तवान्। मया दिनद्वयं कानपूरं गन्तव्यम् अस्ति। भवती कदा प्रत्यागमिष्यति? कार्यक्रमः सम्यक् आसीत् खलु? आम्, सा सम्यक् गायति। नमस्ते। संस्कृतव्यवहारसाहस्री। सुताः। अग्रजे, शीघ्रम् अत्र आगच्छतु। किम् अस्ति? एतत् पश्यतु, अद्य अहं किं प्राप्तवान्। बहु सुन्दरम् अस्ति। कुतः प्राप्तवान्? अहं कक्ष्यायां पुरस्काररूपेण प्राप्तवान्। आगच्छतु, मात्रे दर्शयामः। भवान् पुनः मम वर्णलेखनीः स्वीकृतवान् किम्? आम्, अहं मम लेखनीः पाठशालायां विस्मृतवान्। प्रतिदिनं भवान् पाठशालायां यत्किमपि विस्मरति एव। भवती माम् एतत् विवृणोति किम्? इदानीं न, किञ्चित् कालानन्तरं करोमि। दूरदर्शनस्य ध्वनिं किञ्चित् न्यूनं करोतु। मम पादकन्दुकं मा स्वीकरोतु। मम वस्तूनि भवतः मित्रेभ्यः मा ददातु। अद्य अहं भवत्याः पाटलवस्त्रं धरामि किम्? नमस्ते। संस्कृतव्यवहारसाहस्री। आम्, धरतु, किन्तु मलिनं मा करोतु। मार्गे शिशिरेण सह मिलितवान्। पवनः भवन्तम् आह्वयति। अद्य अहं मित्रैः सह भोजनालयं गच्छामि। अहम् अपि भवद्भिः सह आगच्छामि किम्? मास्तु, भवतः जामिता भवेत्। भवान् कृपया मनसि पठतु। भवान् मम वचनं न श्रुतवान्, अतः एवम् अभवत्। सर्वदा केवलम् अटनम्, अध्ययनं किमपि नास्ति किं भवत्याः? भवान् बहु पठति न वा? मम कार्यं कृतवान् किम्? अरेरे, अहं विस्मृतवान् एव। भवान् सर्वदा एवमेव वदति। क्षम्यतां, श्वः अवश्यं करिष्यामि। अहं जानामि स्म। मम टिप्पणीपुस्तकं दृष्टवान् किम्? कस्मैचित् दत्तवान् स्यात्। ह्यः अत्रैव आसीत्। नमस्ते। संस्कृतव्यवहारसाहस्री। मम किञ्चित् साहाय्यं करोति किम्? अहम् इदानीं बहु व्यस्तः अस्मि। एतत् मह्यं ददाति किम्? अवश्यं स्वीकरोतु। व्यजनस्य वेगं न्यूनं करोमि किम्? इदानीमपि दूरदर्शनं पश्यन् अस्ति। श्वः आरभ्य भवतः परीक्षा खलु? त्वरयतु भ्रातः, पूर्वमेव विलम्बः अभवत्। अद्य क्रिकेट् स्पर्धायाम् अस्माकं गणस्य जयः अभवत्। इदानीं निद्रां करोतु भोः। अहं पितरं सूचयामि। अतिथिः। नमस्ते, आगच्छतु। सुधीरः गृहे अस्ति किम्? आम्, अस्ति। उपविशतु, सः स्नानं कुर्वन् अस्ति।
इदानीमेव श्रीरङ्गस्य गृहं गतवान्। एकघण्टानन्तरम् आगमिष्यति। किमपि कार्यम् आसीत् किम्? नमस्ते, संस्कृतव्यवहारसाहस्री। आम्, तस्मात् मम पुस्तकं स्वीकरणीयम् आसीत्। तस्मै एकः सन्देशः दातव्यः अस्ति। जलम् आवश्यकं किम्? आम्, आवश्यकम्। व्यजनं चालयति किम्? अद्यतनं समाचारपत्रम् उत्पीठिकायाम् अस्ति। पानीयं किं स्वीकरोति? भवती किम् इच्छति, चायम् अथवा काफी? अहं काफी न पिबामि। चाये शर्करा मास्तु। एतत् कार्यानं भवतां किम्? आम्, अस्माकमेव। कदा क्रीतवन्तः? गतमासे क्रीतवन्तः। किञ्चित् विश्रान्तिम् अनुभवतु। रात्रिभोजनम् अस्माभिः सह करोति खलु? अहम् इदानीमेव कृत्वा आगतवान्। नमस्ते, संस्कृतव्यवहारसाहस्री। सुधीरेण सह एव करिष्यामि। निद्रा सम्यक् अभवत् किम्? निद्रा सम्यक् आसीत्। ह्यः रात्रौ निद्रा एव नासीत्। अहम् इदानीं साधयामि। इदमिदानीमेव आगतवान्, किञ्चित् कालं तिष्ठतु। न, मम बहूनि कार्याणि सन्ति। भोजनानन्तरं गच्छतु। अद्यैव गन्तव्यं किम्? इतोपि दिनद्वयं तिष्ठतु। पुनः आगच्छतु। असन्तोषः। कथम् एवम् अभवत्? अहं किं जानामि? कस्य कृत्यम् एतत्? अहं न जानामि। अहं न कृतवान्। भवान् एव एतस्य सर्वस्य मूलम्। भवत्याः एव दोषः, न तु मम। भवान् किमर्थं मां दूषयति? अहं निर्दोषः अस्मि। सः भवतः प्रीतिपात्रं खलु? नमस्ते, संस्कृतव्यवहारसाहस्री। इदानीं किमर्थं मां पृच्छति? इतः परम् अत्र मा आगच्छतु। भवन्तं कः पृष्टवान्? भवती स्वकार्यं पश्यतु। मम कथनं तु शृणोतु भवान्। अहं यत्किमपि श्रोतुं न इच्छामि। तर्हि यत् भवान् इच्छति तत् करोतु। प्रत्युत्तरं मा वदतु। भवान् असत्यं वदति। मम स्वभावः तादृशः न। भवान् किमर्थं सर्वदा कोपं करोति? सर्वस्य अपि मितिः भवेत्। भवदुक्तं सर्वमपि अङ्गीकर्तुं न शक्यम्। तत् कर्तुं मम समयः नास्ति। विषयस्य वर्धनं मास्तु। असम्बद्धं मा प्रलपतु। भवान् यद्वदति तत् कदापि न करोति। तद्विषये एकं शब्दमपि मा उच्चारयतु। नमस्ते, संस्कृतव्यवहारसाहस्री। तेन सह मा क्रीडतु इति शतवारम् उक्तवती। मां न कोपयतु। उच्चैः मा वदतु। भवता यत् कर्तुं शक्यते तत् करोतु। पुनः पुनः तमेव विषयं मा आनयतु। अन्यत् किमपि कार्यं नास्ति किं भवतः? एतादृशम् आचरणम् अहं न सहे। यत्किमपि कार्यं सम्यक् कर्तुं न शक्नोति भवान्। तर्हि इतः परं भवान् एव पश्यतु एतत् सर्वम्। तर्हि भवान् स्वयमेव किमर्थं न करोति? मम समयः नास्ति, न चेत् अहमेव अकरिष्यम्। मध्ये सम्भाषणं मा करोतु। भवान् अवगन्तुम् एव न इच्छति।
सा भवतः समस्या। एतत् भवतः कार्यं भवानेव करोतु। अहं तत् किमर्थं करोमि? नमस्ते, संस्कृतव्यवहारसाहस्री। भवान् कदापि समये नागच्छति। अत्र मम वचनं कः शृणोति? सः सर्वत्र दर्वीं चालयति। भवान् तूष्णीं तिष्ठतु। संकीर्णवाक्यानि। कथम् आसीत्? अङ्गीकृतं खलु? कति इच्छति? अद्य एव किम्? इदानीमेव किम्? आगन्तव्यं सखे। तदर्थं किम्? तत् किमपि मास्तु। न दृश्यते? समाप्तं किम्? तथापि आवश्यकं न आसीत्। तथा किमपि नास्ति। न विस्मरतु। अन्यच्च तदनन्तरं तावदेव खलु? तत् तथा न। नमस्ते, संस्कृतव्यवहारसाहस्री। तस्य कः अर्थः? आम् सखे, एवमेव। तथैव अस्तु। जानामि मित्र। आम्, तत् सत्यम्। समीचीना सूचना। किञ्चिदेव। किमर्थं तत् न भवति? भवतु नाम। ओहो, तथा किम्? एवमपि अस्ति किम्? अतः किम्? नैव खलु? भवतु। अन्तः आगच्छतु। सर्वथा मास्तु। अस्तु किम्? किमर्थं भोः? प्राप्तं खलु? प्रयत्नं करोमि। तथा न वदतु। तत्र कोऽपि सन्देहः नास्ति। तत् अहं न ज्ञातवान्। कदा ददाति? नमस्ते, संस्कृतव्यवहारसाहस्री। प्रायः परश्वः। तथा भवति किम्? अद्य भवतः कः कार्यक्रमः? बहुदिनेभ्यः सः परिचितः। तस्य कियत् धैर्यम्? भवान् न उक्तवान् एव। भवतु, चिन्तां न करोतु। तेन किमपि न सिद्ध्यति। सः सर्वथा अप्रयोजकः। पुनरपि एकवारं प्रयत्नं कुर्मः। मौनमेव उचितम्। तद्विषये तत्र अहं किमपि न वदामि। तर्हि समीचीनम्। एवं चेत् कथम्? मां स्मारयतु। तम् अहं सम्यक् जानामि। भवतः सर्वम् अहं जानामि। तदानीमेव उक्तवान् खलु? कदा उक्तवान् भोः? नमस्ते, संस्कृतव्यवहारसाहस्री। यत्किमपि भवतु, सः बहु समीचीनः। तद्विषये चिन्ता मास्तु। तथैव इति न नियमः। कर्तुं शक्यं किञ्चित् समयः अपेक्ष्यते। एतावत् अपि कृतवान्। द्रष्टुम् एव न शक्यते। तत्रैव कुत्रापि स्यात्। यथार्थं वदामि। एवं भवितुम् अर्हति। अहं तावदपि न जानामि किम्? तत्र गत्वा किं करिष्यति? पुनः आगच्छतु। मम कोऽपि क्लेशः नास्ति। एतत् कष्टाय न। भोः, तत् आनीतवान् किम्? भवन्तं कः उक्तवान्?
किञ्चिदनन्तरम् आगच्छेत्। नमस्ते। संस्कृतव्यवहारसाहस्री। प्रायः तथा न स्यात्। चिन्ता मास्तु, श्वः ददातु। अहं पुनः सूचयिष्यामि। अद्य आसीत् किम्? अवश्यम् आगमिष्यामि। प्रमोदः अस्ति किम्? किमर्थं तत् एवं जातम्? तत्र आसीत् किम्? कुतः आनीतवान्? अन्यत् किमपि कार्यं नास्ति। एतत् सत्यं खलु? तत् अहमपि जानामि। तावत् आवश्यकं न। भवतः का हानिः? किमर्थम् एतावान् विलम्बः? यथेष्टम् अस्ति। भवतः अभिप्रायः कः? एतस्य किं कारणम्? स्वयमेव करोति किम्? उक्तमेव वदति सः। अन्यथा बहु कष्टम्। स्पष्टं न जानामि। निश्चयः नास्ति। नमस्ते। संस्कृतव्यवहारसाहस्री। कुत्र आसीत् भवती? भीतिः मास्तु। भयस्य कारणं नास्ति। तद् अहं बहु इच्छामि। कियत् लज्जास्पदम्। मम तु आक्षेपः नास्ति। सः शीघ्रकोपी। तीव्रं मा परिगणयतु। बहु जल्पति भोः। एषा केवलं किं वदन्ति। एवमेव आगतवान्। विना कारणं किमर्थं तत्र गन्तव्यम्? भवतः वचनं सत्यम्। तदा तत् न स्फुरितम्। किमर्थं तावती चिन्ता? भवतः किं कष्टम् अस्ति? एवं न भवितव्यम् आसीत्। अस्माकं गृहे सर्वे अस्वस्थाः। मशको मशकः। मशकजालः कुत्र? नमस्ते। संस्कृतव्यवहारसाहस्री। कर्मकराः एव दुर्लभाः। शुभाशयाः। दीपावली शुभाशयाः। युगादि शुभाशयाः। मकरसङ्क्रमणस्य शुभाशयाः। पोङ्गल शुभाशयाः। नववर्षस्य शुभाशयाः। नववर्षं नवचैतन्यं ददातु। भवतः वैवाहिकजीवनं शुभमयं भवतु। नवदम्पत्योः वैवाहिकजीवनं सुमधुरं भूयात्। सफलतायै अभिनन्दनम्। भवदीयः समारम्भः यशस्वी भवतु। शतं जीव शरदो वर्धमानः। शुभाः ते पन्थानः। नमस्ते।